उदाकरेण पुस्तकं ददानमीशरूपिणं तथापरेण मुद्रितं नमत्तमो विनाशिनीं कुसुम्भवाससावृतं विभूतिभासि पालकं नताघनाशने रतं नमामि शङ्करं गुरुं नमामि शङ्करं गुरुं पराशरात्मज प्रियं पवित्रित क्षमातरं पुराणसारवेदिनं सनन्दनादिसेवितं प्रसन्नवक्त्रपङ्कजं प्रपन्ननोकरक्षकं प्रकाशिताद्वितीयतत्त्वमाश्रयामि देशिकम् सुदां सुशेखराक्षकं सुदीन्द्रसेव्यपादुकं सुतादिमोहनाशकं सुशान्तिदान्तिदायकं समस्तवेदपारगं सहस्रसूर्यभासुरं समाहिताखिलेन्द्रियं सदा भजामि शङ्करम् यमीन्द्रचक्रवर्तिनं यमादियोगवेदिनं यथार्थतत्त्वबोधकं यमान्तकात्मजार्चकं यमेव मुक्तिकाङ्क्षया समाश्रयन्ति सज्जना नमाम्यगं सदा गुरुं तमेव शङ्कराभिगम् स्वभार्य एव निर्भरोऽयात्मनोदयानुतं धरित्रविप्रमन्दिरे सुवर्णवृष्टिमानयन् प्रदर्श्य विस्मयाम्बुधौ न्यमज्जयः समाञ्जनां स एव शङ्करः सदा जगद्गुरुर्गतिर्मम जगद्गुरुर्गतिर्मम यदीयपुण्यजन्मना प्रसिद्धिमापकालटी यदीयशिष्यतां व्रजन् सतोटकोऽपि पप्रते ययेव सर्वदेहिनां विमुक्तिमार्गदर्शका नराकृतिं सदाशिवं तमाश्रयामि सद्गुरुं तमाश्रयामि सद्गुरुं सनातनस्य वर्त्मनः सदैव पालनाय चतुर्दिशासु सम्मटा छकारलोकविस्तृता विभाण्डकात्मजाश्रमादिसुस्तनेषु पावना तमेव लोकशङ्करं नमामि शङ्करं गुरुं नमामि शङ्करं गुरुं यदीयहस्तवारिजातसुप्रतिष्ठिता सति प्रसिद्धशृङ्गभूधरे सदा प्रशान्तिभासुरे स्वभक्तपालनव्रता विराजते हि शारदा शशङ्करकृपानिधि करोतु मामनेन सं करोतु मामनेन सं इमं स्तवं जगद्गुरोर्गुणानुवर्णनात्मकं समाधरेण यः पठे धनन्यभक्तिसंयुता समाप्नुयात् समीहितं मनोरथं नरोचिरात् दयानिदेश शङ्करस्य सद्गुरो प्रसादतः सद्गुरो प्रसादतः दयानिदेश शङ्करस्य सद्गुरो प्रसादतः सद्गुरो प्रसादतः दयानिदेश शङ्करस्य सद्गुरो प्रसादतः सद्गुरो प्रसादतः